संस्कृत ईपीजी पाठशालायां भवतां भवतीनाञ्च स्वागतं करोमि। मम नाम हरेराम त्रिपाठी अस्ति। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागस्य आचार्यः अध्यक्षश्च अस्मि। इदानीं सांख्यकारिकामाश्रित्य सांख्यदर्शनस्य ये प्रमुखाः सिद्धान्ताः सन्ति तेषु अन्यतमः सिद्धान्तः त्रिविधदुःखानि प्रमाणानि च वर्तेते। अतः इदानीं त्रिविधानां दुःखानां स्वरूपम् अथ च सांख्यशास्त्रे यानि प्रमाणानि सन्ति तानि सर्वाणि आश्रित्य व्याख्यानं करिष्यामि। तत्र त्रिविधदुःखानि तेषां निवृत्त्युपायाः तत्त्वानां परिचयः प्रमाणानि चेति पाठांशस्य मुख्यानि तत्त्वानि सन्ति। पाठेऽस्मिन् ये मुख्य शीर्षकाः सन्ति तेषु अधोलिखिताः आध्यात्मिकदुःखं, शारीरदुःखं, मानसिकदुःखं, आदिभौतिकं दुःखं, आधिदैविकं दुःखं, दुःखनिवृत्तेः लौकिकोपायः, दुःखनिवृत्तेः वैदिकोपायः, दुःखनिवृत्तेः सांख्यशास्त्रोपायः, मूलप्रकृतिः, प्रकृतिविकृतयः, विकृतयः, प्रमाणं, प्रत्यक्षप्रमाणं, अनुमानप्रमाणं, पूर्ववद अनुमानं, सामान्यतो दृष्टानुमानं, शेषवद अनुमानम्, आगमः, सर्वेषां प्रमाणानां त्रिषु प्रमाणेषु अंतर्भाव प्रक्रिया च। एते विषयाः पाठेऽस्मिन् मुख्याः सन्ति। तान् सर्वान् स्वीकृत्य तेषां संक्षिप्तविवेचनम् इदानीमेव मया क्रियते। सांख्यदर्शनस्य मुख्यप्रयोजनं मोक्षस्य प्राप्तिरेव विद्यते। मोक्षस्य प्राप्तिस्तु प्रकृतिपुरुषयोः विवेकज्ञानात् जायते। मोक्षस्तु त्रिविधानां दुःखानाम् आत्यन्तिक निवृत्तिः। स च लौकिकसाधनेन वा वैदिकसाधनेन भवितुमर्हति इत्यस्य उपस्थापनं विधाय तन्निराकरिष्यामि। सांख्यतत्त्वानां चतुर्विधः विभागः भवति। प्रकृतिः, प्रकृतिविकृतिः, विकृतिः अनुभय रूपश्चेति। मानाधीनामेयसिद्धिः, प्रमेयसिद्धिप्रमाणाद्धि इति नियमात् प्रमाणानां निरूपणमपि आवश्यकमस्ति। अन्यमतस्वीकृतप्रमाणानाम् अन्तर्भावपूर्वक त्रिविधप्रमाणानां निरूपणं पाठेऽस्मिन् भविष्यति। एते विषयाः सांख्यकारिकायाः अध्येतॄणां कृते परमावश्यकः वर्तते इति प्रतिभाति। साक्षात् भगवतः परमेश्वरस्य अवतारभूतः कपिलः सांसर्गिक धर्मज्ञान वैराग्यैश्वर्यसम्पन्नः सांख्यशास्त्रस्य उपदेशं स्वशिष्याय आसुरये दत्तवान्। आसुरिः पञ्चशिखाय सांख्यशास्त्रस्य ज्ञानं प्रदत्तवान्। एवं रीत्या गुरुपरम्परया इदं ज्ञानम् ईश्वरकृष्णः प्राप्तवान्। तेन सांख्यकारिकायाः निर्माणं कृतवान्। अस्यां सांख्यकारिकायां 72 कारिकाः सन्ति। तत्र संक्षिप्तरूपेण सांख्यतत्त्वानां निरूपणं विद्यते। दुःखानाम् आत्यन्तिकनिवृत्तिरेव मोक्षपदार्थः। स च भारतीयदर्शनानां मुख्यं प्रयोजनं विद्यते। दुःखानां निवृत्त्यर्थं त्रयोपायाः सन्ति। लौकिकोपायः, वैदिकोपायः, सांख्यशास्त्रोपायश्च। यद्यपि सांख्यशास्त्रोपायोपेक्षया वैदिकोपायः सुकरः तदपेक्षया लौकिकोपायः अति सुकरो विद्यते, तर्हि सांख्यशास्त्रोपायः व्यर्थः इति जिज्ञासायां दुःखानां स्वरूपं तन्निवृत्त्युपायाः तेषु सांख्यशास्त्रोपायः एव सम्यक् वर्तते इत्यस्य निरूपणम् अस्मिन् व्याख्याने भविता इति। व्यवहारभूमौ परीक्षकजनसम्पदि वा अवागन्तुम् इष्टम् अभिलषितं संदिग्धत्वेन सप्रयोजनत्वेन च जिज्ञासा गोचरम् अर्थं प्रतिपादयन् बोधयितोपदेष्टा
समादर पुरस्सर श्रवणीय वचनो भवति। हेयोपादेय विवेक निपुणाधीशनातिशयवतां संशययुक्तं प्रयोजनरहितं जिज्ञासा नरहं वस्तु प्रतिपादयन् वर्तमानस्तु जनः प्रेक्षावद्भिः श्रद्धेय वचनतया न गृह्यते। नायं लौकिकः नापि परीक्षकः इति न्यायात् असौ कः अर्थः यस्य प्रतिपादनेन अवधेय वचनो भवति यश्च प्रेक्षावन् जिज्ञासा गोचरः इत्येवं जिज्ञासा जायते। तत्र वाचस्पति मिश्रो वदति स चैषा प्रतिपित्सोऽर्थो यो ज्ञातः सन् परमपुरुषार्थाय कल्पते। प्रारब्धुम् अभिलषितं यच्छास्त्रं तस्य यो विषयः पंचविंशति तत्व निर्णयात्मकः तद्गोचरज्ञानस्य दुःखात्यन्तो परम रूप परम पुरुषार्थस्य साधनं यद् विवेकज्ञानं तस्य हेतुत्वात् ईश्वर कृष्णो वदति। दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतु दृष्टे सापार्था चिन् नैकान्तात्यन्ततो भावात्। यदि दुःखं जगति न स्यात् तर्हि शास्त्रविषयः न जिज्ञास्येत। विद्यमानमपि तद् दुःखं यदि त्यक्तुम् अभिलषितं न स्यात् तर्हि सांख्यशास्त्रविषयः न जिज्ञास्येत। त्यक्तुम् अभीष्टमपि तद् दुःखं यदि पौरुषेण यत्नेन नापनेयं स्यात् तर्हि सांख्यतत्त्वज्ञानविषयः न जिज्ञास्येत। न अभावो विद्यते सतः इति सांख्यशास्त्रनियमात् दुःखस्य नित्यत्वात् तस्य नाशो न भवितुमर्हति वा तटस्थ नित्यत्वाभावेन अपनेतुम् अर्हत्वे अपि तदपनयन साधना परिज्ञानात् वा अपनेयत्वं न भवितुमर्हति। अपनयनस्य उपायस्य परिचयात् दुःखस्य अपनेतुं शक्यत्वेपि प्रकृतशास्त्रविषयज्ञानस्य तन्नाशस्य असाधनत्वात् यदि विवेकज्ञानं साधनं न स्यात् तर्हि शास्त्रविषयो न जिज्ञास्येत। यद्वा पंचविंशतितत्त्वानां विवेकज्ञानापेक्षया सुकरस्य इतरस्य उपायान्तरस्य विद्यमानत्वेपि यदि विवेकज्ञानम् अन्यथा सिद्धं स्यात् तर्ह्यपि शास्त्रविषयो न जिज्ञास्येत। दुःखं नास्ति नापि अजिहासितम् इति चेन्न लौकिकोपायोपेक्षया सांख्यशास्त्रोपायः श्रेयस्करः। दुःखानाम् आत्यन्तिक निवृत्तेः आध्यात्मिक दुःखम् आत्मानम् अधिकृत्य जायमानम् आध्यात्मिकं दुःखम्। आत्मानं देहम् अधिकृत्य जायमानं यत् नैसर्गिकम् अशनायादिकं यच्च धातु प्रकोपादिजन्यं ज्वरातिसारादि यच्च आत्मानम् अंतःकरणम् अधिकृत्य जायमानं कामादिजन्यं दुःखं तत्सर्वम् आध्यात्मिकमिति। अतएव उच्यते वाचस्पतिमिश्रेण आध्यात्मिकं द्विविधं शरीरं मानसञ्च। वातपित्त श्लेष्मणां वैषम्य निमित्तं मानसं काम क्रोध लोभ मोह भैर्ष्यादि विषाद विषय विशेषाद दर्शन निबंधनम सर्वं चैतद अंतरोपाय साध्यत्वात् आध्यात्मिकं दुःखं शारीरं दुःखं। वातपित्त श्लेष्मणां वैषम्यात् जायमानं दुःखं शारीरं दुःखं भवति। यथा शरीरे वायुविकारः शरीरे ज्वरः शरीरे अतिसारः शरीरे पित्तादि विकारश्चेत्यादयः शारीरस्य दुःखस्य कारणं भवति। मानसिकं दुःखं यद्यपि सम्पूर्णं दुःखं मनोधर्मत्वेन मनसः जन्यत्वात् मानसमेव भवति तथापि मनोमात्रजन्यत्वं यत्र वर्तते तदेव दुःखं मानसमिति। कामाज्जन्यं क्रोधाज्जन्यं लोभाज्जन्यं मोहाज्जन्यं भयाज्जन्यं ईर्ष्यायाः जन्यं विषादाज्जन्यं विषय विशेषा दर्शनाज्जन्यंच दुःखं मानस दुःखं भवति। आधिभौतिकं प्राणिनः अधिकृत्य उद्भवति तद् आधिभौतिकं। यथा नृप शत्रु पाटच्चर क्रूर पशु
वन मृग सुकादि यतत्रि सरीसृप वृश्चिक शलभ मूषकादि जंगम जन्यम सर्वमेव दुःखमिति विशालतरुस्तंभस्य आकस्मिक भंगे सति तधस्तन प्राणभृतः प्रायणमपि आघातेन भवति स्थावर निमित्तञ्च एतानि सर्वाणि दुःखानि आदिभौतिकानि अतएव वाचस्वत मिश्रैरुक्तम आदिभौतिकम मानुष पशु सरीसृप स्थावर निमित्तम आदिभौतिकम यक्ष राक्षस विनायक ग्रहावेश निबंधनम आधिदैविकम देवान अधिकृत्य जायमानम आदिभौतिकम दुःखम भवति देवादि सहकृत मनोजन्यत्वम आदिदैविक दुःखस्य लक्षणम यक्ष राक्षस विनायक ग्रहावेश निबंधनत्वम आदिभौतिकस्य लक्षणम इति वाचस्पति मिश्रः केचन टीकाकाराः वदन्ति यक्षादीन दिवः प्रभवान् वात वर्षा तप शीतोष्णादीन वा निमित्तीकृत्य जायते तदाधि दैविकम् अग्निप्रकोपः वातच्चलनं जलप्रलयः इंद्रस्य वज्रप्रहारः भूकंपः हिमवृष्टिः यक्षः राक्षसः विनायकः ग्रहाः डाकिनी भूत भैरव मलिनदेवः मंत्रः तंत्रश्चित्यादिजन्यं सर्वं दुःखं दैवात् भवति अतएव एतानि सर्वाणि दुःखानि आदिदैविकानि भवन्ति दुःखनिवृत्तेः लौकिकोपायः अर्के चिन्मधुविन्देत किमर्थं पर्वतं व्रजेत् इष्टस्यार्थस्य संसिद्धौ को विद्वान् यत्नमाचरेत् इति नियमात् यदि सुगमरीत्या कार्यस्य सिद्धिः स्यात् तर्हि कष्टाय याससाध्यं कार्यं कथमपि समीचीनं न भवितुमर्हति यदि लौकिकोपायेन त्रिविधानां दुःखानां निवृत्तिः भवितुमर्हति तदा अनेक जन्मायास साध्यं विवेकज्ञानं तज्जन्यं दुःखानां निवृत्तिः कथमपि सम्यग् नास्ति लौकिकोपायस्तु शारीर दुःखानां प्रतिकाराय वैद्यपरामर्शेन औषधीनां सेवनं मानसस्य दुःखस्य प्रतिकाराय मनोज्ञस्त्रयः प्राप्तिः समीचीनाहारस्य स्वीकारः चन्दनस्य विलेपनं वस्त्रालङ्कारादि विषय प्राप्तिश्च सुकरोपायो वर्तते एवं आदिभौतिक दुःख निवृत्तये नीतिशस्त्राभ्यासः कुशलता उचितावासवासः योगाभ्यासश्चित्यादयः सुकरः उपायोऽस्ति आदिभौतिकस्य दुःखस्य निवृत्तये मणिमन्त्रौषधाद्युपयोगः सुकरः अतएवोक्तं दोषोपसर्ग प्रीवाश्च ये तो नोपद्रवास्तं समभिद्रवन्ति गुणैः समुख्यं सकतैरुपेतं यः पद्मरागं प्रयतो बिभर्मि एवं प्रकारेण मणिप्रकरणे मणिधारणस्य महत्त्वं दर्शितमस्ति कृह्णा मरीच सिन्धुत्थ धूगोरोचनाकृतम् अंजनां सर्वदेवादि कृतोन्मादहरं परम् इत्यनेन औषधस्यापि उपद्रव विद्रावकत्वं प्रतिपादितं भवति अनया रीत्या त्रिविधानां दुःखानां निवृत्तिः लौकिकोपायेन भवितुम् अर्हति यदि तदा सांख्यशास्त्रोपायः व्यर्थः दुःखनिवृत्तिः वैदिकोपायः त्रिविध दुःखानां निवृत्तिः लौकिकोपायेन भवितुम् अर्हति तर्हि सांख्यशास्त्रोपायः व्यर्थः इति पूर्वं मया प्रतिपादितं तत्र ईश्वरकृष्णो वदति इति चेन्न एकान्तात्यन्ततो भावात् बहुवारमपि कामिनी समुपभोग रसायनादि सेवन शास्त्राद्यभ्यास मणिमंत्राद्यनुष्ठान यज्ञ होम देवाराधना करण लक्ष्मी भोग भोजन पान विलेपन वस्त्रालंकारणादीनां सम्यग् उपभोगेन कृते सत्यपि सम्यग् उपभोगेन कृते सति सत्यपि शरीरस्य मानसस्य च दुःखस्य प्रशमनं न दृश्यते अतः लौकिकोपाये अनैकान्तिकत्वं वर्तते अतएव लौकिकोपायः ऐकान्तिकात्यन्तिक दुःख निवृत्तेः हेतुः नास्ति अनात्यन्तिकत्वमपि तत्र विद्यते तथा च दृष्टोपायेषु मुमुक्षूणां जिज्ञासा न भवति ऐकान्तिकात्यन्तिक दुःख निवर्तकत्वाभावात् अत्यंत दुःख निवृत्तेः उपायः दृष्ट साधनं मा भवतु
परंतु वैदिकोपायस्तु अस्त्येव यथा स्वर्गकामो यजेत इत्यादि श्रुत्या ज्योतिष्ठोमादि यागात्मकस्य सहस्रदिवसात्मककालेन निवर्तनीयानुष्ठानस्य कर्मकलापस्यैकान्तिकात्यन्तिक दुःख निवर्तकत्वम् अवगम्यते। यतो हि स्वर्गस्वरूपं निरूपयन् आह यन्न दुःखेन संभिन्नं न च ग्रस्तमनन्तरम् अभिलाषोपनीतं च तत्सुखं स्वः पदास्पदम् इति तंत्रवार्तिकोक्त्या भविष्यत्कालीन दुःखानधिकरण ध्वंसा प्रतियोगी यथेष्टानुचारयित्री दुःखमात्रावगाही स्वर्गस्थानं प्रतीयते। दुःखस्य विरोधि सुखमेव स्वर्ग इति तच्च सुखम आनुश्रविकोपाय साध्यम तथा च समूलमुन्मूलयिष्यति दुःखम आनुश्रविकोपायः। उक्तमपि अपाम सोमम अमृता अभूम इति श्रुत्या सोमपानम आस्वाद्य अमृतत्वं लब्धवानेति। अमृतत्वं च मृतत्वाभावः मृतत्वं च प्रकृतेः विनाशित्वं विनाशाभावः स्वर्गे वर्तते अथ च सुखस्यापि उपलब्धिः तत्र अस्ति। अतएव आनुश्रविकोपाय विषयिणी जिज्ञासा युक्ता भवति। दुःखनिवृत्तेः सांख्यशास्त्रोपायः आनुश्रविकोपायः लौकिकोपायेन तुल्यो वर्तते। सोमादियागस्य पशुबीजादि वध साधनत्वं वर्तते। अतएव वैदिकोपाये अविशुद्धि दोषो वर्तते। अविशुद्धिर्नाम हिंसा सा च प्राणवियोगात्मिका अत्र ग्राह्या वर्तते। ज्योतिष्ठोमे च देवतायै हवनकर्मणि सुखजनका पूर्वजनकत्वं विद्यते। अतएव वैदिक कर्मकलापः ऐकान्तिकात्यन्तिक दुःखत्रय निवर्तको न भवति दुःख मिश्रित सुखजनकत्वात् इति प्रथमानुमानं फलति। स्वल्पः संकरः सपरिहारः सप्रत्यवमर्शः इति। स्वल्पः संकरः ज्योतिष्ठोमादि जन्य प्रधाना पूर्वस्य पशुहिंसा जन्य पापा पूर्वेण सह संकरो दोषः स च सपरिहारः प्रायश्चित्तेन परिहर्तुं शक्यः। यदि च यजमानेन प्रमादतः प्रायश्चित्तं नानुष्ठितं चेत् तदा स्वर्गभोगसमये सप्रत्यवमर्शः इति। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये इत्यादि विष्णु सहस्र स्मृतेः। यतो वा इमानि भूतानि यायन्ते येन जातानि जीवन्ति यत्प्रयन्ति अभिसंविशन्ति इत्यादि श्रुत्या स्वर्गादेः क्षयित्वं प्रतिपादितं विद्यते। नित्यनैमित्तिक प्राकृतात्यन्तिक भेदाच्च चतुर्विध प्रलयेषु ब्रह्मांड लय निश्चयादिति। अतः स्वर्गस्य अमृतत्वं नास्ति। स्वर्गेऽपि ज्योतिष्ठोमकारिणः साधारणाः देवाः भवन्ति। वाजपेयादि यागकारिणस्तु स्वर्गाधिपत्यमिन्द्रस्थानं प्राप्नुवन्ति। अतः वैदिकोपाये अतिशय दोषो वर्तते। अविशुद्धिक्षयः अतिशयश्चेति त्रयाणां दोषाणां वैदिकोपाये विद्यमानत्वात् लौकिकोपायवत् वैदिकोपायः दुःखत्रयाणां निवृत्तौ साधनं न भवितुम् अर्हति। वैदिकोपायेनापि त्रिविधानां दुःखानाम् ऐकान्तिकात्यन्तिक निवृत्तिर्न भवितुम् अर्हति। लौकिकोपाय वैदिकोपायापेक्षया सत्वपुरुषान्यता प्रत्ययरूपः सांख्यशास्त्रोपायः श्रेयस्करः। सचोपायः प्रकृतिः व्यक्तानि बुद्धिः अहंकार एकादशेन्द्रियाणि पंचतन्मात्राणि पंचमहाभूतानि च पुरुषश्चेत्यादीनां विवेकज्ञानात् मोक्षस्य प्राप्तिर्भवति। दुःखानाम् आत्यन्तिकैकान्तिक निवृत्तिरेव मोक्षपदार्थः। सुख दुःख भोग निवृत्ति पुरुषे मोक्षः। सांख्यशास्त्रोपाय एव दुःखात्यन्तिक निवृत्तौ साधनं भवितुम् अर्हति। अतएव ईश्वरकृष्णैरुक्तं दृष्टवदानुश्रविकः स ह्यविशुद्धिक्षयातिशययुक्तः तद्विपरीतः श्रेयान् व्यक्ताव्यक्तज्ञविज्ञानात्। अर्थात लौकिकोपायवत् वैदिकोपायेनापि दुःखानाम् आत्यन्तिक निवृत्तिर्न संभवति। तत्र अविशुद्धिक्षयातिशय दोषाः भवन्ति। एतदपेक्षया श्रेयस्करोपायः
सांख्यशास्त्रस्यैव वर्तते व्यक्तस्य अव्यक्तस्य ज्ञस्य च विवेकज्ञानमेव। मूलप्रकृतिः जगतः कार्यसङ्घातस्य प्रादुर्भावकारणं मूलप्रकृतिः अस्ति। तस्याः कारणान्तरं नोपलभ्यते, अतएव सा अविकृतिः। अजन्यत्वे सति जनकत्वं मूलप्रकृतेः लक्षणमिति। प्रकृत्यात्मकानि द्रव्याणि सत्प्रजस्तमांसि न तु गुणाः। संयोगवत्वात् लघुत्व गुरुत्व चलत्वादि धर्मवत्वाच्च। प्रकृतिविकृतयः महदाद्याः महान् अहङ्कारः पंचतन्मात्राणि शब्दस्पर्शरूपरसगन्धतन्मात्राणि च प्रकृतिविकृतयः सन्ति। महत्तत्वम् अहङ्कारस्य जनकत्वात् प्रकृतिः, मूलप्रकृतिजन्यत्वाच्च विकृतिः। एवं अहङ्कारतत्त्वं तन्मात्राणाम् इन्द्रियाणां च जनकत्वात् प्रकृतिः, महत्तत्वजन्यत्वात् विकृतिः। एवं शब्दस्पर्शरूपरसगन्धतन्मात्राणि आकाशवायुतेजो जलपृथिवीनां जनकत्वात् प्रकृतयः अहङ्कारजन्यत्वात् विकृतयः भवन्ति। तथा च तत्त्वविभाजकधर्मावच्छिन्नजनकत्वे सति जन्यत्वं प्रकृतिविकृतेः लक्षणं विकृतयः। षोडकस्तु विकारः षोडशसङ्ख्यापरिमितो गणः षोडशकः। मनः श्रोतत्वक् चक्षुरसनाघ्राणवाक्पाणिपादपायूपस्थानि एकादशेन्द्रियाणि पृथिव्यप्तेजो वायवाकाशात्मकानि तेति। षोडशकः संघातो विकार एव। अहङ्कारजन्यत्वात् इन्द्रियाणां विकारत्वं भवति। तन्मात्रेभ्यः उत्पन्नत्वात् पृथिव्यादिभूतानां विकारत्वञ्च भवति। तत्त्वविभाजकधर्मावच्छिन्ना जनकत्वे सति जन्यत्वं विकारस्य लक्षणं। व्यक्ताव्यक्तज्ञानां साधारणस्वरूपं प्रतिपादयन्नाह ईश्वरकृष्णः। मूलप्रकृतिरविकृतिः प्रकृतिविकृतयः सप्त। षोडकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः। पुरुषस्तु अजन्यत्वात् जनकत्वाच्च न प्रकृतिः भवति न विकृतिः भवति। प्रमाणं प्रमीयते अनेन इति व्युत्पत्त्या प्रमायाः करणं प्रमाणं भवति। तच्च प्रमाणं सांख्ययोगनये त्रिविधं भवति। प्रत्यक्षम् अनुमानं शब्दश्चेति भेदात्। सांख्ययोगमते बहिरिन्द्रियप्रणालिकया अन्तस्तु तद्व्यतिरेकेण बुद्धिवृत्तयो विषयाकाराः भवन्ति। तादृश्यस्ताः ततः परावृत्य च बुद्ध्यात्मिका अपि बुद्धिगतं यच्चेतनप्रतिबिम्बं तत्रारूढा भवन्ति। तदा चेतनस्तदाकारापन्नैव भवति। तदानीं संशयरहिता ब्रह्मभिन्ना अनधिगतविषया बुद्धिवृत्तिः प्रमादिविधा भवति। बुद्धिवृत्तिः पौरुषेयो बोधश्च। प्रमाणमपि द्विविधं भवति। इन्द्रियादयः बुद्धिवृत्तिश्च। यदा पौरुषेयबोधस्य प्रमात्वं भवति तदा बुद्धिवृत्तेः प्रमाणत्वं। यदा च बुद्धिवृत्तेः प्रमात्वं भवति तदा इन्द्रियादीनां प्रमाणत्वं। प्रमारूपं फलं पुरुष निस्मात्रम् उच्यते। पुरुषस्तु प्रमायाः साक्षी भवति न तु प्रमाता भवति। अस्मिन् मते सा च प्रमा क्वचिदनुमित्यात्मिका क्वचित् शब्दबोधात्मिका वा बुद्धिवृत्तिः भवति। सांख्ययोगनये असंदिग्धा विपरीता नधिगत विषया चित्तवृत्तिः इन्द्रिय तत्सन्निकर्षादयश्च प्रमाणानि भवति। प्रमाणानि भवन्ति। प्रमाणानां भेदं प्रतिपादयन् आह सांख्यकारिकाकारः। दृष्टम् अनुमानमाप्तवचनं च सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणमिष्टं प्रमेयसिद्धिप्रमाणाद्धि। अर्थात प्रमेयाणां सिद्धि प्रमाणेनैव भवति। प्रत्यक्षम् अनुमानम् आप्तवचनं च त्रिविधमेव प्रमाणं भवति। सर्वेषां प्रमाणानाम् एतेषु प्रमाणेषु अन्तर्भावात् प्रत्यक्षप्रमाणं प्रतिविषयाध्यवसायत्वं प्रत्यक्षप्रमाणस्य लक्षणं। विसिन्वन्ति विषयिणं ज्ञानम् अनुबध्नन्ति स्वेन रूपेण निरूपणीयं कुर्वन्ति इति विषयाः। त्रिगुणानां साम्यावस्था स्वरूपा प्रकृतेः भिन्नाः चेतनबुद्ध्यादयः सूक्ष्माः पृथिव्यादयश्च स्थूला यावन्तो विषयाः भवन्ति। तत्र स्थूलास्तु अस्मदादीनां विषयाः सूक्ष्माश्च योगिनाम् ऊर्ध्वस्रोतसाञ्च विषयाः। विषयं विषयं प्रति वर्तते इति तत् प्रतिविषयम् इन्द्रियं तथा च इन्द्रियसन्निकृष्टम् इन्द्रियमिति तस्मिन् अध्यवसायस्तदाश्रितः
तथा च व्यवसायो नाम तमसः परा भवे सति बुद्धौ सत्त्वस्वभावात् निर्मला ज्ञानरूपा बुद्धिवृत्तिर्जायते सा प्रमाणपदवाच्या भवति। एवं वृत्त्या विषय सन्निकृष्टेन्द्रियजन्य बुद्धिवृत्तिः प्रत्यक्ष प्रमाणम तथा च विषय सन्निकृष्टेन्द्रियजन्य बुद्धिवृत्त्याख्य व्यापारेण चेतना शक्तेः बुद्धिवृत्तौ प्रतिबिंबो भवति सच फलमिति। अतएव बुद्धिवृत्ति प्रतिबिंबितं चैतन्यं प्रमा पौरुषेयो बोधो भवति यद्वा प्रतिविषयो नियत विषयः अध्यवशीयते निश्चीयते अनेन इंद्रियेण तत्सन्निकर्षेण वा सह प्रतिविषयाध्यवसायः चक्षुरादीन्द्रियाणि तत्सन्निकर्षाश्च एवं वृत्त्या इंद्रियाणि तत्सन्निकर्षाश्च प्रमाणानि भवन्ति। अनुमानं तल्लिंगलिंगिपूर्वकत्वम् अनुमानस्य लक्षणं लिंगयति गमयति लीनम अर्थम इति लिंगम व्याप्यम हेतु हुआ व्याप्तेः आशयो हेतु भवति साध्येन सह हेतोः संबंधः वा व्याप्तिः साध्या भावद अवर्तिः व्याप्तिः हेतु समानाधिकरणात्यंताभावा प्रतियोगी साध्य समानाधिकरणम हेतु वा व्याप्तिः लिंगम व्याप्यत्वेन अस्य अस्तिति लिंगी व्यापकम साध्यम अर्थात हेतुवृत्ति व्याप्ति निरूपकम साध्यम लिंगी तथा च व्यापक ज्ञान पूर्वकत्वम अनुमानस्य लक्षणम यद्वा पक्षधर्मता ज्ञान पूर्वकत्वम अनुमानम पूर्ववत शेषवत सामान्यतो दृष्ट भेदेन अनुमानम त्रिविधम भवति। पूर्ववत अनुमानम कारणेन कार्यम यत्र अनुमीयते तद अनुमानम पूर्ववत अनुमानम यथा गमनम भविष्यत्कालीन वृष्टिमत् गंभीर ध्वान बलाकादि मेघवत्वात् अत्र मेघेन कारणेन वृष्टेः अनुमानम शेषवद अनुमानम यत्र कार्येण कारणम अनुमीयते तदनुमानम शेषवद अनुमानम यथा नद्याः पूर्णत्वं शीघ्रत्वं च दृष्ट्वा वृष्टेरनुमानं भवति परिपूर्णा इयं नदी वृष्टिमती वेगवन् मलिनकच्चरादि वहनशील प्रवाहत्वात् इति। सामान्यतो दृष्टानुमानम कार्य कारण भिन्न हेतु का अनुमानम सामान्यतो दृष्टानुमानम यथा अन्यत्र दृष्टस्य अन्यत्र अवलोकनम इति देशांतर प्राप्ति मानादित्यः गगनवान् प्रातः प्राङ्मुखावस्थितस्य व्यक्तेः दर्शन विषयस्य तस्याधुना परावृत्य दर्शन विषयत्वात् आगमः आप्तश्रुतित्वम् आगमस्य लक्षणं यद्वा वाक्यजनितं वाक्यार्थ ज्ञानम आगमः प्रमाणम यद्वा श्रवण विषयीभूतः शब्दः प्रमाणम तथा च वेदाः प्रमाणम लोके केषाञ्चन पुरुषाणां वाक्यानि प्रमाणानि भवन्ति सर्वेषां प्रमाणानां त्रिषु प्रमाणेषु अंतर्भाव प्रक्रिया न्यायमीमांसकादीनां मते अन्यान्यपि प्रमाणानि भवन्ति तर्हि कथं त्रीण्येव प्रमाणानि भवन्ति इति चेन्न सादृश्यज्ञानस्वरूपस्य उपमानस्य प्रत्यक्षे अंतर्भावो भवति यथा स्मर्यमाणायां गवि गवय सादृश्यज्ञानं प्रत्यक्षम् अर्थापत्ति प्रमाणस्य अनुमाने अंतर्भावो भवति बाह्ये अस्ति गृहासत्वे सति जीवितत्वात् इत्यनुमानेन अर्थापत्ति प्रमाणस्य अनुमाने अंतर्भावो भवति अनुपलब्धि प्रमाणस्य प्रत्यक्ष प्रमाणे अंतर्भावो भवति। अत्र घटस्यात् तर्हि उपलभ्येत नोपलभ्यते अतः नास्ति इति प्रतीत्या घटाभावस्य प्रत्यक्षं भवति संभव प्रमाणस्य अनुमाने अंतर्भावो भवति यथा खार्यां द्रोणाढक प्रस्थाद्यवगमः अनिर्दिष्ट प्रवक्त्रिकं प्रवाद पारंपर्य मात्रम इति होचुः वृद्धाः इति ऐतिह्यम तत् न प्रमाणम आप्त प्रवक्त्रिकत्वे शब्द प्रमाणे एवांतर्भावो भवितुमर्हति। विषय संग्रह पाठेस्मिन् त्रिविधानां दुःखानां स्वरूपं मया तत्रैव आध्यात्मिक दुःखस्य भेदोपि निरूपितः दुःख निराकरणाय लौकिकोपायानां वैदिकोपायानां यथाविधि स्वरूपं निरूप्य तत्र दोषान् प्रदर्श्य सांख्यशास्त्रोपायस्य विशिष्टत्वमपि प्रदर्शितम् अस्ति। जगतः मूलकारणस्य प्रकृतेः स्वरूपं प्रकृतिविकृतेः स्वरूपं विकृतेश्च स्वरूपमपि दर्शितमस्ति। प्रमाणाधीनं हि प्रमेयं भवति इति सिद्धान्तानुसारं सांख्यनये प्रमाणस्य स्वरूपं तस्य भेदोपि अत्र निरूपितः। तदनन्तरं
सांख्यमते प्रत्यक्षानुमानागमानां सोदाहरणं लक्षणं मया विहितम् इति। तत्रैव अनुमानस्य भेदोऽपि प्रतिपादितः। सर्वेषाम् उपमानादिप्रमाणानां त्रिषु प्रमाणेषु अन्तर्भावस्य प्रक्रियापि दिग्दर्शिता भवति। पाठेऽस्मिन् दुःखानां स्वरूपस्य तेषां निवृत्तेरुपायाः प्रकृत्यादीनां प्रमाणानां च संक्षिप्तविवेचनम् अत्र विहितमस्ति। ये अध्ययनं कुर्वन्ति तेभ्यः सर्वेभ्यः धन्यवादं वितरामि।